10வது ஸ்கந்தம் 21வது அத்தியாயம் வேணுகீதம். ஸ்ரீசுகவாச்ச இத்தம் சரத் ஸ்வச்ச ஜலம் பத்மாகர சுகந்தினா ன்யவிஷத்வாயுனா வாதம் சகோ கோபாலகோச்சுதஹ कुसुमितवनराजिशुष्मिभृङ्ग द्विजकुलघुष्टसरस्सरीन्महीध्रम् मधुपतिरवगाह्य चारयन् गाः सह पशुपालबलश्चुकूजवेनुम् तत्व्रजस्त्रिय आश्रुत्य वेणुगीतं स्मरोदयम् काश्चित् परोक्षं कृष्णस्य स्वसखीभ्योऽन्ववर्णयन् तद्वर्णयितुमारब्धाः स्मरन्त्यः कृष्णचेष्टितं नाशकन् स्मरवेगेन विक्षिप्तमनसो नृप बर्हापीडं नटवरवपुः कर्णयोः कर्णिकारं बिभ्रद्वासः कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुधयां पूरयन् गोपवृन्दैः बृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः इति वेणुरवं राजन्ने सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रियः सर्वाः वर्णयन्त्योभिरेभिरे गोप्य ऊचुः अक्षन्वतां फलमिदं न परं विदामः सख्यः पशूननुविवेश यतोर्वयस्यैः वक्त्रं व्रजेशसुतयोरनुवेणुजुष्टम् यैर्वानिपीतमनुरक्तकटाक्षमोक्षम् चूतप्रवालबर्हस्तबकोत्पलाब्ज मालानुपृक्तपरिधान विचित्रवेषं मध्ये विरेजतुरलं पशुपालगोष्ठ्याम् रङ्गे यथा नटवरौ क्व च गायमानौ गोप्यः किमाचरदयं कुशलं स्म वेणुः दामोदराधरसुधाम् अपि गोपिकानां भुङ्क्ते स्वयं यदवसिष्टरसं हृदिन्यो हृष्यत्वचोऽश्रुमुमुचुः तरवो यथार्याः वृन्दावनं सखिभुवो वितनोति कीर्तिं यद्देवकी सुतपदाम्बुजलब्धलक्ष्मी गोविन्दवेणुमनुमत्तमयूरनृत्यम् प्रेक्षाद्रिसान्वपरतान्यसमस्तसत्त्वम् धन्यास्म मूढमतयोऽपि हरिण्ययेता यानन्दनन्दनमुपात्त विचित्रवेषम् आकर्ण्यवेणुरनितं सह कृष्णसाराः पूजां दधुर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्सवरूपशीलं श्रुत्वा च तत्
क्वनितवेणुविचित्रगीतम् देव्यो विमानगतय स्मरणुन्नसारा भ्रश्यत्प्रसूनकबरा मुमुहुर्विनीभ्यः गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुत्तभितकर्णपुटैः पिबन्त्यः शावास्नुतस्तनभयकवलास्मतस्थुः गोविन्दमात्मनिदृशाश्रुकलास्पृशन्त्यः प्रायो भताम्बविहगामुनयो वनेऽस्मिन् कृष्णे क्षितं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रवालान् शृण्वन्त्यमीलितदृशो विगतान्यवाचः नद्यस्तदा तदुपधार्य मुकुन्दगीतम् आवर्तलक्षितमनोभव भग्नवेगाः आलिङ्गनस्थगितमूर्मिभुजैर्मुरारेः गृह्णन्ति पादयुगलं कमलोपहाराः दृष्ट्वा तपे व्रजपशून् सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तम् प्रेम प्रवृद्ध उदितः कुसुमावलीभिः सख्युर्व्यधात् स्ववपुषाम्बुध आथपत्रम् पूर्णाः पुलिन्द्य उरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्धर्शनस्मररुजस्तृणरूषितेन लिम्पन्त्य आननकुचेषु जहुस्तदाधिम् हन्तायमद्रिरबला हरिदासवर्यो यत् रामकृष्णचरणस्पर्शप्रमोदः मानं तनोति सहगो गणयोस्तयोर्यते पानीयसूयवसकन्दरकन्दमूलैः घागोपकैरनुवनं नयतोरुधार वेणुस्वनैकलपदैः तनिभृत्सु सख्यः अस्पन्दनं गतिमतां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतः या वृन्दावनचारिणः वर्णयन्त्यो मिथो गोप्यः क्रीडास्तन्मयतां ययुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वेणुगीतं नाम एकविंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।